सञ्जय उवाच एतच्छ्रुत्वा केशवस्य कृताञ्जलिर्वेपमानः किरीटी नमस्कृत्वा भूय एवाह कृष्णं सगद्गदं भीतभीतः प्रणम्य सञ्जय उवाच एतच्छ्रुत्वा केशवस्य एतच्छ्रुत्वा वचनं केशवस्य कृताञ्जलिर्वेपमानः किरीटी कृताञ्जलिर्वेपमानः किरीटी नमस्कृत्वा भूय एवाह कृष्णम् नमस्कृत्वा भूय एवाह कृष्णं स गद्गदम् भीतभीतः प्रणम्य स भीत भीत उवाच भीतभीतः प्रणम्य सञ्जय उवाच एतच्छ्रुत्वा कृताञ्जलिर्वेपमानः किरीटी नमस्कृत्वा भूय एवाह कृष्णं स भीतभीतः प्रणम्या